Adishankara's Upadesha Sahasri, Chapter 18, Shloka 1 to Shloka 120. As the shloka is too long for a single video, I have divided the entire shlokas into 4 parts. This is the third part. Chapter 18, Shloka 1. येनात्मना विलीयन्त उद्भवन्ति च वृत्तयः नित्यावगतये तस्मै नमोऽधिप्रत्ययात्मने. श्लोका 2. प्रमथ्यवज्रोपमयुक्तिसम्भृतैः श्रुतेररात्रिं शतशो वचोऽसिभिः ररक्ष वेदार्थिनिधिं विशालधीर्नमो यतीन्द्रियाय गुरोर्गरीयसे. श्लोका 3. नित्यमुक्तः सदैवास्मीत्येवं चेन्न भवेन्मतिः किमर्थं श्रावयत्येवं मातृवच्छ्रुतिरादृता. श्लोका 4. सिद्धा देवाहमित्यस्माद् युष्मद्धर्मो निषिध्यते रज्ज्वाम् इवाहि धीर्युक्ता तत्त्वमित्यादिशासनैः. श्लोका 5. शास्त्रप्रामाण्यतो ज्ञेया धर्मादेरस्थिता यथा विशापोः यथा ध्यानाद् स्मृतिः स्यात् पाप्मनस्तथा. श्लोका 6. सद्ब्रह्माहं करोमीति प्रत्ययावात्मसाक्षिकौ तयोरज्ञानजस्यैव त्यागो युक्ततरो मतः. श्लोका 7. सदस्मीति प्रमाणोत्थ धीरन्यातन्निबोद्भव प्रत्यक्षादिनिभावापि बाध्यते दिग्भ्रमादिवत्. श्लोका 8. कर्ता भोक्तेति यच्छास्त्रं लोकबुद्ध्यनुवादितत् सदस्मीति श्रुतेर्जाता बाध्यते नित्यैतयैव धीः. श्लोका 9. सदैव त्वमसीत्युक्ते नात्मनो मुक्ततां स्थिरां प्रपद्यते प्रसञ्चक्षामतो युक्त्यानुचिन्तयेत्. श्लोका 10. सकृदुक्तं न गृह्णाति वाक्यार्थज्ञोऽपि यो भवेत् अपेक्षतेत एवान्यद् अवोचामद्वयं हि तत्. श्लोका 11. नियोगो प्रतिपन्नत्वात् कर्मणां स यथा भवेत् अविरुद्धो भवेत् तावद् यावत् संवेद्यता दृढा. श्लोका 12. चेष्टितं च तथा मिथ्या स्वच्छन्दः प्रतिपद्यते प्रसङ्ख्यानमतः कार्यं यावदात्मानुभूयते. श्लोका 13. सदस्मीति च विज्ञानमक्षजो बाधते ध्रुवं शब्दोत्थं दृढसंस्कारो दोषैश्चाकृष्यते बहिः. श्लोका 14. श्रुतानुमानजन्मानौ सामान्यविषयौ यतः प्रत्ययवक्षजो वश्यं विशेषार्थो निवारयेत्. श्लोका 15. वाक्यार्थप्रत्ययी कश्चित् निर्धुक्को नोपलभ्यते यदि वा दृश्यते कश्चिद् वाक्यार्थश्रुतिमात्रतः. श्लोका 16. निर्धुक्कोऽतीतदेहेषु कृतभावोऽनुमीयते चर्या नो शास्त्रसंवेद्या स्याद् अनिष्टं तथा सति. श्लोका 17. सदसीति फलं चोक्त्वा विधेयं साधनं यतः न तदन्यत् प्रसङ्ख्यानात् प्रसिद्धार्थमिहेष्यते. श्लोका 18.
तस्मादनुभवायैव रसं चक्षीतयत्नतः त्यजन् साधन तत्साध्य विरुद्धं शमनादिमान्। श्लोक 19 नैति देवं रहस्यानां नेति नेत्यवसानतः क्रियासाध्यं पुराश्राव्यं न मोक्षो नित्यसिद्धतः। श्लोक 20 पुत्रदुःखं यथाध्यस्तं नित्या दुःखे स्व आत्मनि अहं कर्ता तथाध्यस्तं पित्रा दुःखे स्व आत्मनि। श्लोक 21 सोऽध्यासो नेति नेतीति प्राप्तवत् प्रतिषिध्यते भूयोऽध्यासविधिः कश्चित् कुतश्चिन्नोपपद्यते। श्लोक 22 आत्मनिह यथाध्यासः प्रतिषेधस्तथैव च मलाध्यासनिषेधौखे क्रियेते च यथा बुधैः। श्लोक 23 प्राप्तश्चेत् प्रतिषिध्येत मोक्षो नित्यो भवेद् ध्रुवम् अतो प्राप्तनिषेधोऽयं दिव्यज्ञचयनादिवत्। श्लोक 24 सम्भाव्यो गोचरे शब्दः प्रत्ययो वा न चान्यथा न सम्भाव्यौ तदात्मत्वाद् अहं कर्तुस्तथैव च। श्लोक 25 अहं कर्तात्मनि न्यस्तं चैतन्ये कर्तृतादियत् नेति नेतीति तत्सर्वं साहंकर्ता निषिध्यते। श्लोक 26 उपलभिः स्वयं ज्योतिः दृशिः प्रत्यक्षदक्रियः साक्षात् सर्वानतरः साक्षी चेता नित्यो गुणोद्वयः। श्लोक 27 सन्निधौ सर्वदा तस्य स्यात् तदा भोऽभिमानकृत् आत्मात्मीयं द्वयं चातः स्यादहं मम गोचरः। श्लोक 28 जातिकर्मादिमत्वाद्धि तस्मिन् शब्दस्त्वहङ्कृति न कश्चिद् वर्तते शब्दः तदभावात् स्व आत्मनि। श्लोक 29 आभासो यत्र तत्रैव शब्दाः प्रत्यग्दृशिं स्थिताः लक्षयेयुर्न साक्षात् तमभिदद्युः कथञ्चन। श्लोक 30 न ह्यजात्यादिमान् कश्चिदर्थः शब्दैः निरूप्यते आत्माभासो यतोऽहङ्कृद् आत्मशब्दैः तथोच्यते। श्लोक 31 उल्मुखादौ यथाज्ञर्थाः परार्थत्वान् न चाञ्जसा मुखादन्यो मुखाभासो यथा दर्शानुकारतः। श्लोक 32 आभासान् मुखमप्येवम् आदर्शानुवर्तनात् अहं कृत्यात्मनिर्भासो मुखाभासवदिष्यते। श्लोक 33 मुखवत् स्थित आत्मान्यो अविविक्तौ तौ तथैव च संसारी च स इत्येक आभासो यस्त्वहङ्कृति। श्लोक 34 वस्तुच्छाया स्मृतेरन्यन् माधुर्यादि च कारणम् ज्ञैकदेशो विकारो वा तदाभासाश्रयः परे। श्लोक 35 अहङ्कर्तैव संसारी स्वतन्त्र इति केचन अहङ्कारादिसन्तानः संसारी नान्वयि पृथक्। श्लोक 36 इत्येवं सौगता आहुस्तत्र न्यायो विचार्यताम् संसारिणां कथात्वास्तां प्रकृतं त्वधुनोच्यते। श्लोक 37 मुखाभासो य आदर्शे
धर्मो नान्यतरस्य सः द्वयोरेकस्य चेद् धर्मो विविक्तोऽन्यतरे भवेत्। श्लोका 38 मुखेन व्यपदेशात् स मुखस्यैवेति चेन्मतम् नादर्शानुविधानाच्च मुखे सत्यविभावतः। श्लोका 39 द्वयोरेवेति चेत्तन्न द्वयोरेवाप्यदर्शनात् अदृष्टस्य सतो दृष्टिः स्याद् राहोश्चन्द्रसूर्ययोः। श्लोका 40 राहोः प्रागेव वस्तुत्वं सिद्धं शास्त्रप्रमाणतः छायापक्षे त्ववस्तुत्वं तस्य स्यात् पूर्वयुक्तितः। श्लोका 41 छायाक्रान्तेर्निषेधोऽयं न तु वस्तुत्वसाधकः न ह्यर्थान्तरनिष्ठं सद् वाक्यमर्थान्तरं वदेत्। श्लोका 42 माधुर्यादिच्च यत्कार्यम् उष्णद्रव्याध्यसेवनात् छायाया न तद्दृष्टत्वाद् अपामेव च दर्शनात्। श्लोका 43 आत्माभासाश्रयाश्चैवं मुखाभासाश्रया यथा गम्यते शास्त्रयुक्तिभ्याम् आभासा सत्वमेव च। श्लोका 44 न दृशे रविकारित्वाद् आभासस्याप्यवस्तुतः नाचितित्वादहङ्कर्तृः कस्य संसारिता भवेत्। श्लोका 45 अविद्यामात्र एवातः संसारोऽस्त्वविवेकतः कूटस्थेनात्मना नित्यम् आत्मवानात्मनीवसः। श्लोका 46 रज्जुसर्पो यथा रज्ज्वा सात्मकः प्राग्विवेकतः अवस्थुः सन्नपि ह्येष कूटस्थेनात्मना तथा। श्लोका 47 आत्माभासाश्रयश्चात्मा प्रत्ययैः स्वैर्विकारवान् सुखी दुःखी च संसारी नित्य एवेति केचन। श्लोका 48 आत्माभासा परिज्ञानाद् यथात्म्येन विमोहिताः अहङ्कर्तारमात्मेति मन्यन्ते ते निरागमाः। श्लोका 49 संसारो वस्तु संस्तेषां कर्तृभोक्तृत्वलक्षणः आत्माभासाश्रयाज्ञानात् संसरन्त्यविवेकतः। श्लोका 50 चैतन्याभासता बुद्धेः आत्मनस्तत्स्वरूपता स्याच्छेत्तं ज्ञानशब्दैश्च वेदः शास्तीति युज्यते। श्लोका 51 प्रकृति प्रत्ययार्थौ यौ भिन्नावेकाश्रयौ यथा करोति गच्छतीत्यादौ दृष्टौ लोकप्रसिद्धितः। श्लोका 52 ज्ञानयोर्ध्याश्रयत्वं तु लोके दृष्टं स्मृतौ तथा जानात्यर्थेषु को हेतुः वध्याश्रयत्वे निगद्यताम्। श्लोका 53 आत्माभासस्तु तिष्माच्यो ध्यात्वत्तश्च धियक्रियाः उभयं च विवेकेन जानातीति उच्यते मृषा। श्लोका 54 न बुद्धेः अवबोधोऽस्ति नात्मनो विद्यते क्रिया अतो नान्यतरस्यापि जानातीति च युज्यते। श्लोका 55 नाप्यतो भावशब्देन ज्ञप्तिरित्यपि युज्यते न ह्यात्मा विक्रियामात्रो नित्य आत्मेति शासनात्। श्लोका 56 न बुद्धेः बुद्धिवाच्यत्वं करणं न हुयि कर्तृकम् नापि ज्ञायत इत्येवं कर्मशब्दैः निरुच्यते। श्लोका 57
न एषामेक एवात्मा निर्दुःखो विक्रियः सदा तेषां स्याच्छब्दवाच्यत्वं ज्ञेयत्वं चात्मनः सदा। श्लोका 58 यदाहङ्कर्तृरात्मत्वं तदा शब्दार्थमुख्यता नाशनायादिमत्वात्तु श्रुतौ तस्यात्मतेष्यते। श्लोका 59 हन्त तर्हि न मुख्यार्थो नापि गौणः कथञ्चन जानातीत्यादिशब्दस्य गतिर्वाच्या तथापि तु। श्लोका 60 शब्दानाम यथार्थत्वे वेदस्याप्यप्रमाणता सा च नेष्टा ततो ग्राह्या गतिरस्य प्रसिद्धितः। श्लोका 61 प्रसिद्धिः मूढलोकस्य यदि ग्राह्या निरात्मता लोकायतिकसिद्धान्तः स चानिष्टः प्रसज्यते। श्लोका 62 अभियुक्त प्रसिद्धिश्चेत् पूर्ववद् दुर्विवेकता गतिशून्यं न वेदोऽयं प्रमाणं संवदत्युत। श्लोका 63 आदर्शमुखसामान्यं मुखस्येष्टं हि मानवैः मुखस्य प्रतिबिम्बो हि मुखाकारेण दृश्यते। श्लोका 64 यत्र यस्यावभासस्तु तयोरेवाविवेकतः जानातीति क्रियां सर्वो लोको वक्ति स्वभावतः। श्लोका 65 बुद्धेः कर्तृत्वमध्यस्य जानातीति ज्ञ उच्यते तथा चैतन्यमध्यस्य ज्ञत्वं बुद्धेः इहोच्यते। श्लोका 66 स्वरूपं चात्मनो ज्ञानं नित्यं ज्योतिः श्रुतेर्यतः न बुद्ध्या क्रियते तस्मान् नात्मनान्येन वा सदा। श्लोका 67 देहेऽहं प्रत्ययो यद्वज् जानातीति च लौकिकाः वदन्ति ज्ञानकर्तृत्वं तद्वद्बुद्धेः तथात्मनः। श्लोका 68 बौद्ध्यैस्तु प्रत्ययैरेवं क्रियमाणैश्च चिन्निभैः मोहिताः क्रिये ज्ञानम् इत्याहुस्तार्किका जनाः। श्लोका 69 तस्माद् ज्ञाभासमुद्धीनाम् अविवेकात् प्रवर्तिताः जानातीत्यादिशब्दश्च प्रत्ययो या च तत्स्मृतिः। श्लोका 70 आदर्शानुविधायित्वं छायाया अस्य ते मुखे बुद्धिधर्मानुकारित्वं ज्ञाभासस्य तथेष्यते। श्लोका 71 बुद्धेस्तु प्रत्ययाः तस्माद् आत्मा भासेन दीपिताः ग्राहका इव भासन्ते दहन्तीवोल्मुखादयः। श्लोका 72 स्वयमेवावभास्यन्ते ग्राहकाः स्वयमेव च इत्येवं ग्राहकास्तित्वं प्रतिषेधन्ति सौगताः। श्लोका 73 यद्ध्येवं नान्यदृश्यास्ते किं तद्वारणमुच्यताम् भावाभावौ हि तेषां यौ नान्यग्राह्यौ सदा यदि। श्लोका 74 अन्वयी ग्राहकस्तेषाम् इत्येतद् अपि तत्समम् अचितित्वस्य तुल्यत्वाद् अन्यस्मिन् ग्राहके सति। श्लोका 75 अध्यक्षस्य समीपे तु सिद्धिः स्याद् इति चेन्मतम् नाध्यक्षेनुपकारित्वाद् अन्यत्रापि प्रसङ्गतः। श्लोका 76 अर्थी दुःखी च यः श्रोता
सत्वध्यक्षोत हेतरः अध्यक्षस्य च दुःखित्वम् अर्थित्वम् च न ते मतम् श्लोका 77 कर्ताध्यक्षः सदस्मीति नैव सद्ग्रहमर्हति सदेवासीति मिथ्योक्तिः श्रुतेरपि न युज्यते श्लोका 78 अविविच्यो भयं व्यक्ति श्रुतिश्चेत् स्याद् ग्रहस्तथा अस्मदस्तु विविच्यैव त्वमेवेति वदेद्यदि श्लोका 79 प्रत्ययान्वयि निष्ठत्वमुक्तो दोषः प्रसज्यते त्वम् इत्यध्यक्ष निष्ठश्चेद् अहमध्यक्षयोः कथम् श्लोका 80 सम्बन्धो वाच्य एवात्र येन त्वमिति लक्षयेत् द्रष्टृदृश्यत्वसम्बन्धो यद्यध्यक्षे क्रिये कथम् श्लोका 81 अक्रियत्वेऽपि तादात्म्यम् अध्यक्षस्य भवेद् यदि आत्माध्यक्षो ममास्तीति सम्बन्धाग्रहणेन धीः श्लोका 82 सम्बन्धग्रहणं शास्त्राद् इति चेन् मन्यसे नहि पूर्वोक्ताः स्युः त्रिधा दोषा ग्रहो वा स्यान् ममेति च श्लोका 83 अदृशिदृशिरूपेण भाति बुद्धिर्यदा सदा प्रत्यया अपि तस्याः स्युः तप्तायो विस्फुलिङ्गवत् श्लोका 84 आभासस्तदभावश्च दृशेः सीम्नो न चान्यथा लोकस्य युक्तितः स्याताम् तद्ग्रहश्च तथा सति श्लोका 85 नन्वेवं दृशि संक्रान्तिः अयः पिण्डोऽग्निवद्भवेत् मुखाभासवदित्येतद् आदर्शे तन्निराकृतम् श्लोका 86 कृष्णायो रोहिताभासम् इत्येतद् दृष्टमुच्यते दृष्टदार्ष्टान्तुल्यत्वम् न तु सर्वात्मना क्वचित् श्लोका 87 तथैव चेतनाभासं चित्तं चैतन्यवद्भवेत् मुखाभासो यथादर्श आभासश्चोदितो मृषा श्लोका 88 चित्तं चेतनमित्येतद् शास्त्रयुक्तिविवर्जितम् देहस्यापि प्रसङ्गः स्यात् चक्षुरादेस्तथैव च श्लोका 89 तदप्यस्त्विति चेत्तन् न लोकायतिकसङ्गतेः न च धीर्दृशिरस्मीति यद्याभासो न चेतसि श्लोका 90 सदस्मीति धियो भावे व्यर्थं स्यात् तत्त्वमस्यपि युष्मदस्मद्विवेकज्ञे स्याद् अर्थवदिदं वचः श्लोका 91 ममेदं प्रत्ययौ ज्ञेयौ युष्मद्येव न संशयः अहम् इत्यस्मदिष्टः स्याद् अयमस्मीति चोभयोः श्लोका 92 अन्योन्यापेक्षया तेषां प्रधानगुणतेष्यते विशेषणविशेषत्वं तथा ग्राह्यं हि युक्तितः श्लोका 93 ममेदं द्वयमप्येतन् मध्यमस्य विशेषणम् धनी गोमान् यथा तद्वद् देहोऽहं कर्तुरेव च श्लोका 94 बुद्ध्यारूढं सदा सर्वं साहं कर्ता च साक्षिणः तस्मात् सर्वावभासोऽज्ञः किञ्चिदप्यस्पृशन् सदा श्लोका 95 प्रतिलोमम् इदं सर्वं यथोक्तं लोकबुद्धितः अविवेकधियामस्ति नास्ति सर्वं विवेकिनाम् श्लोका 96
अन्वयव्यतिरेकौ हि पदार्थस्य पदस्य च स्यादेतद् अहम् इत्यत्र युक्तिरेवावधारणे। श्लोका 97 नाद्राक्षमहमिति अस्मिन् सुषुप्तेऽन्यन्मनागपि न वारयति दृष्टिं स्वां प्रत्ययं तु निषेधति। श्लोका 98 स्वयं ज्योतिर्न हि द्रष्टुः इत्येवं संविदो स्थिताम् कौटस्थ्यं च तथा तस्याः प्रत्ययस्य च लुप्तताम् स्वयमेवाब्रवीत् शास्त्रम् प्रत्ययावगति पृथक्। श्लोका 99 एवं विज्ञातवाक्यार्थे श्रुतिलोकप्रसिद्धितः श्रुतिस्तत्त्वमसीत्याह श्रोतुर्मोहापनुत्तये। श्लोका 100 ब्रह्मा दाशरथेर्युद्वद् उक्तैवापानुदत्तमः तस्य विष्णुत्वसम्बोधे न यत्नान्तरमोचिवान्। श्लोका 101 अहं शब्दस्य या निष्ठा ज्योतिषी प्रत्यगात्मनि सैवोक्ता सदसीत्येवं फलं तत्र विमुक्तता। श्लोका 102 श्रुतमात्रे न चेत् स्यात् कार्यं तत्र भवेत् ध्रुवम् व्यवहारात् पुरापीष्टः सद्भावः स्वयमात्मनः। श्लोका 103 अशनायादिनिर्मुक्त्यै तत्काला जायते प्रमा तत्त्वम् अस्यादिवाक्यार्थे त्रिषु कालेष्वसंशयः। श्लोका 104 प्रतिबन्धविहीनत्वात् स्वयं चानुभवात्मनः जायेतैव प्रमा तत्र स्वात्मन्येव न संशयः। श्लोका 105 किं सदेव अहमस्मीति किं चान्यत् प्रतिपद्यते सदेव चेदहं शब्दः सता मुख्यार्थ इष्यताम्। श्लोका 106 अन्यच्छेत् सदहङ्ग्राह प्रतिपत्तिर्मृषैव सा तस्मान् मुख्याग्रहे नास्ति वारणावगतेरिह। श्लोका 107 प्रत्ययी प्रत्ययश्चैव यदा भासौ तदर्थता तयोरचितिमत्वाच्च चैतन्ये कल्प्यते फलम्। श्लोका 108 कूटस्थेऽपि फलं योग्यं राजनीव जयादिकम् तदनात्मत्वहेतुभ्यां क्रियायाः प्रत्ययस्य च। श्लोका 109 आदर्शस्तु यदा भासो मुखाकारः स एव सः यथैवं प्रत्ययादर्शे यथा भासस्तदा ह्यहम्। श्लोका 110 इत्येवं प्रतिपत्तिः स्यात् सदस्मीति च नान्यथा तत्त्वम् इत्युपदेशोऽपि द्वाराभावादनर्थकः। श्लोका 111 श्रोतुः स्याद् उपदेशश्चेद् अर्थवत्त्वं तथा भवेत् अध्यक्षस्य न चेदिष्टं श्रोतृत्वं कस्य तद्भवेत्। श्लोका 112 अध्यक्षस्य समीपे स्याद् बुद्धेरेवेति चेन्मतम् न तत्कृतोपकारोऽस्ति काष्ठाद् यद्वन्न कल्प्यते। श्लोका 113 बुद्धौ चेत् तत्कृतः कश्चिन् नन्वेवं परिणामिताम् आभासेऽपि च को दोषः सति श्रुत्याध्यनुग्रहे। श्लोका 114 आभासे परिणामश्चेन् न रज्ज्वादिनिभत्ववत् सर्पादेश्च तथा वोचम् आदर्शे च मुखत्ववत्।
श्लोका 115 नात्मा भासत्वसिद्धिश्चेद् आत्मनो ग्रहणात् पृथक् मुखादेस्तु पृथक् सिद्धिः इह त्वन्योन्यसंश्रयः श्लोका 116 अध्यक्षस्य पृथक् सिद्धावाभासस्य तदीयताम् आभासस्य तदीयत्वे यद्यक्षव्यतिरिक्तताम् श्लोका 117 नैवं स्वप्ने पृथक् सिद्धे प्रत्ययस्य दृशेस्तथा रथादेस्तत्र शून्यत्वात् प्रत्ययस्यात्मनाग्रहः श्लोका 118 अवगत्या हि संव्याप्तः प्रत्ययो विषयाकृतिः जायते स यदाकारः स बाह्यो विषयो मतः श्लोका 119 कर्मेप्सिततमत्वात् स तद्वान् कार्ये नियुज्यते आकारो यत्र चार्प्येत करणं तदिहोच्यते श्लोका 120 यदा भासेन संव्याप्तः स ज्ञातेति निगध्यते त्रयमेतद् विविच्यात्र यो जानाति स आत्मवित् आदिशङ्करास् उपदेशसाहस्री Chapter 18 Shloka 1 to Shloka 120 As the shloka is too long for a single video, I have divided the entire shlokas into 4 parts. This is the third part. Chapter 18 Shloka 1 येनात्मना विलीयन्त उद्भवन्ति च वृत्तयः नित्यावगतये तस्मै नमोऽधिप्रत्ययात्मने श्लोका 2 प्रमथ्यवज्रोपमयुक्तिसम्भृतैः श्रुतेररात्रिं शतशो वचोऽसिभिः ररक्ष वेदार्थिनिधिं विशालधीर्नमो यतीन्द्रियाय गुरोर्गरीयसे श्लोका 3 नित्यमुक्तः सदैवास्मीत्येवं चेन्न भवेन्मतिः किमर्थं श्रावयत्येवं मातृवच्छ्रुतिरादृता श्लोका 4 सिद्धादेवाहमित्यस्माद् युष्मद्धर्मो निषिध्यते रज्ज्वाम् इवाहि धीर्युक्तां तत्त्वमित्यादिशासनैः श्लोका 5 शास्त्रप्रामाण्यतो ज्ञेयां धर्मादेरस्थिता यथा विशापोः यथा ध्यानाद् स्मृतिः स्यात् पाप्मनस्तथा श्लोका 6 सद्ब्रह्माहं करोमीति प्रत्ययावात्मसाक्षिकौ तयोरज्ञानजस्यैव त्यागो युक्ततरो मतः श्लोका 7 सदस्मीति प्रमाणोत्थ धीरन्यातन्निबोद्भव प्रत्यक्षादिनिभावापि बाध्यते दिग्भ्रमादिवत् श्लोका 8 कर्ता भोक्तेति यच्छास्त्रं लोकबुद्ध्यनुवादितत् सदस्मीति श्रुतेर्जाता बाध्यते नित्यैतयैव धीः श्लोका 9 सदैव त्वमसीत्युक्ते नात्मनो मुक्ततां स्थिरां प्रपद्यते प्रसञ्चक्षामतो युक्त्यानुचिन्तयेत् श्लोका 10 सकृदुक्तं न गृह्णाति वाक्यार्थज्ञोऽपि यो भवेत् अपेक्षते त एवान्यद् अवोचामद्वयं हि तत् श्लोका 11 नियोगो प्रतिपन्नत्वात् कर्मणां स यथा भवेत्
अविरुद्धो भवेत् तावद् यावत् संवेद्यता दृढा। श्लोका 12 चेष्टितं च तथा मिथ्या स्वच्छन्दः प्रतिपद्यते प्रसङ्ख्यानमतः कार्यं यावदात्मानुभूयते। श्लोका 13 सदस्मीति च विज्ञानमक्षजो बाधते ध्रुवम् शब्दोत्थं दृढसंस्कारो दोषैश्चाकृष्यते बहिः। श्लोका 14 श्रुतानुमानजन्मानौ सामान्यविषयौ यतः प्रत्यय वक्षजो वश्यं विशेषार्थो निवारयेत्। श्लोका 15 वाक्यार्थप्रत्ययी कश्चित् निर्धुक्को नोपलभ्यते यदि वा दृश्यते कश्चिद् वाक्यार्थश्रुतिमात्रतः। श्लोका 16 निर्धुक्कोऽतीतदेहेषु कृतभावोऽनुमीयते चर्या नो शास्त्रसंवेद्या स्याद् अनिष्टं तथा सति। श्लोका 17 सदसीति फलं चोक्त्वा विधेयं साधनं यतः न तदन्यत् प्रसङ्ख्यानात् प्रसिद्धार्थमिहेष्यते। श्लोका 18 तस्मादनुभवायैव प्रसंचक्षीत यत्नतः त्यजन् साधन तत्साध्य विरुद्धं शमनादिमान्। श्लोका 19 नैति देवं रहस्यानां नेति नेत्यवसानतः क्रियासाध्यं पुराश्राव्यं न मोक्षो नित्यसिद्धतः। श्लोका 20 पुत्रदुःखं यथाध्यस्तं नित्या दुःखे स्व आत्मनि अहं कर्ता तथाध्यस्तं पित्रा दुःखे स्व आत्मनि। श्लोका 21 सोऽध्यासो नेति नेतीति प्राप्तवत् प्रतिषिध्यते भूयोऽध्यासविधिः कश्चित् कुतश्चिन्नोपपद्यते। श्लोका 22 आत्मनीह यथाध्यासः प्रतिषेधस्तथैव च मलाध्यासनिषेधौखे क्रियेते च यथा बुधैः। श्लोका 23 प्राप्तश्चेत् प्रतिषिध्येत मोक्षो नित्यो भवेद् ध्रुवम् अतो प्राप्तनिषेधोऽयं दिव्यज्ञचयनादिवत्। श्लोका 24 सम्भाव्यो गोचरे शब्दः प्रत्ययो वा न चान्यथा न सम्भाव्यौ तदात्मत्वाद् अहं कर्तुस्तथैव च। श्लोका 25 अहं कर्तात्मनि न्यस्तं चैतन्ये कर्तृतादियत् नेति नेतीति तत्सर्वं साहंकर्ता निषिध्यते। श्लोका 26 उपलभिः स्वयं ज्योतिः दृशिः प्रत्यक्षदक्रियः साक्षात् सर्वानतरः साक्षी चेता नित्यो गुणोद्वयः। श्लोका 27 सन्निधौ सर्वदा तस्य स्यात् तदा भोभिमानकृत् आत्मात्मीयं द्वयं चातः स्यादहं मम गोचरः। श्लोका 28 जातिकर्मादिमत्वाद्धि तस्मिन् शब्दस्त्वहङ्कृति न कश्चिद् वर्तते शब्दः तदभावात् स्व आत्मनि। श्लोका 29 आभासो यत्र तत्रैव शब्दाः प्रत्यग्दृशिं स्थिताः लक्षयेयुर्न साक्षात् तमभिदद्युः कथञ्चन। श्लोका 30 न ह्यजात्यादिमान् कश्चिदर्थः शब्दैः निरूप्यते
आत्माभासो यतोऽहङ्कृद् आत्मशब्दैः तथोच्यते। श्लोक 31 उल्मुखादौ यथाज्ञर्थाः परार्थत्वान् न चाञ्जसा मुखादन्यो मुखाभासो यथा दर्शानुकारतः। श्लोक 32 आभासान् मुखमप्येवम् आदर्शानुवर्तनात् अहं कृत्यात्मनिर्भासो मुखाभासवदिष्यते। श्लोक 33 मुखवत् स्थित आत्मान्यो अविविक्तौ तौ तथैव च संसारी च स इत्येक आभासो यस्त्वहङ्कृती। श्लोक 34 वस्तुच्छाया स्मृतेरन्यन् माधुर्यादि च कारणम् ज्ञैकदेशो विकारो वा तदा भासाश्रयः परे। श्लोक 35 अहङ्कर्तैव संसारी स्वतन्त्र इति केचन अहङ्कारादिसन्तानः संसारी नान्वयि पृथक्। श्लोक 36 इत्येवं सौगता आहुस्तत्र न्यायो विचार्यताम् संसारिणां कथात्वास्तां प्रकृतं त्वधुनोच्यते। श्लोक 37 मुखाभासो य आदर्शे धर्मो नान्यतरस्य सः द्वयोरेकस्य चेद् धर्मो विविक्तोऽन्यतरे भवेत्। श्लोक 38 मुखेन व्यपदेशात् स मुखस्यैवेति चेन्मतम् नादर्शानुविधानाच्च मुखे सत्यविभावतः। श्लोक 39 द्वयोरेवेति चेत्तन्न द्वयोरेवाप्यदर्शनात् अदृष्टस्य सतो दृष्टिः स्याद् राहोश्चन्द्रसूर्ययोः। श्लोक 40 राहोः प्रागेव वस्तुत्वं सिद्धं शास्त्रप्रमाणतः छायापक्षे त्ववस्तुत्वं तस्य स्यात् पूर्वयुक्तितः। श्लोक 41 छायाक्रान्तेर्निषेधोऽयं न तु वस्तुत्वसाधकः न ह्यर्थान्तरनिष्ठं सद् वाक्यमर्थान्तरं वदेत्। श्लोक 42 माधुर्यादिच्च यत्कार्यम् उष्णद्रव्याध्यसेवनात् छायाया न तद्दृष्टत्वाद् अपामेव च दर्शनात्। श्लोक 43 आत्माभासाश्रयाश्चैवं मुखाभासाश्रया यथा गम्यते शास्त्रयुक्तिभ्याम् आभासा सत्वमेव च। श्लोक 44 न दृशे रविकारित्वाद् आभासस्याप्यवस्तुतः नाचितित्वादहङ्कर्तृः कस्य संसारिता भवेत्। श्लोक 45 अविद्यामात्र एवातः संसारोऽस्त्वविवेकतः कूटस्थेनात्मना नित्यम् आत्मवानात्मनीवसः। श्लोक 46 रज्जुसर्पो यथा रज्ज्वा सात्मकः प्राग्विवेकतः अवस्थुः सन्नपि ह्येष कूटस्थेनात्मना तथा। श्लोक 47 आत्माभासाश्रयश्चात्मा प्रत्ययैः स्वैर्विकारवान् सुखी दुःखी च संसारी नित्य एवेति केचन। श्लोक 48 आत्माभासा परिज्ञानाद् यथात्म्येन विमोहिताः अहङ्कर्तारमात्मेति मन्यन्ते ते निरागमाः। श्लोक 49 संसारो वस्तु संस्तेषां कर्तृभोक्तृत्वलक्षणः आत्माभासाश्रयाज्ञानात् संसरन्त्यविवेकतः। श्लोक 50 चैतन्याभासता बुद्धेः
आत्मनस्तत्स्वरूपता स्याच्छेत्तं ज्ञानशब्दैश्च वेदः शास्तीति युज्यते। श्लोक 51 प्रकृति प्रत्ययार्थौ यौ भिन्नावेकाश्रयौ यथा करोति गच्छतीत्यादौ दृष्टौ लोकप्रसिद्धितः। श्लोक 52 ज्ञानयोर्ध्याश्रयत्वं तु लोके दृष्टं स्मृतौ तथा जानात्यर्थेषु को हेतुः वध्याश्रयत्वे निगद्यताम्। श्लोक 53 आत्मा भासस्तु तिष्माच्यो ध्यात्वत्तश्च धियक्रियाः उभयं च विवेकेन जानातीति उच्यते मृषा। श्लोक 54 न बुद्धेः अवबोधोऽस्ति नात्मनो विद्यते क्रिया अतो नान्यतरस्यापि जानातीति च युज्यते। श्लोक 55 नाप्यतो भावशब्देन ज्ञप्तिरित्यपि युज्यते न ह्यात्मा विक्रियामात्रो नित्य आत्मेति शासनात्। श्लोक 56 न बुद्धेः बुद्धिवाच्यत्वं करणं न हुयि कर्तृकम् नापि ज्ञायत इत्येवं कर्मशब्दैः निरुच्यते। श्लोक 57 न एषामेक एवात्मा निर्दुःखो विक्रियः सदा तेषां स्याच्छब्दवाच्यत्वं ज्ञेयत्वं चात्मनः सदा। श्लोक 58 यदाहङ्कर्तृरात्मत्वं तदा शब्दार्थमुख्यता नाशनायादिमत्वात्तु श्रुतौ तस्यात्मतेष्यते। श्लोक 59 हन्त तर्हि न मुख्यार्थो नापि गौणः कथञ्चन जानातीत्यादि शब्दस्य गतिर्वाच्या तथापि तु। श्लोक 60 शब्दानाम यथार्थत्वे वेदस्याप्यप्रमाणता सा च नेष्टा ततो ग्राह्या गतिरस्य प्रसिद्धितः। श्लोक 61 प्रसिद्धिः मूढलोकस्य यदि ग्राह्या निरात्मताम् लोकायतिकसिद्धान्तः स चानिष्टः प्रसज्यते। श्लोक 62 अभियुक्त प्रसिद्धिश्चेत् पूर्ववद् दुर्विवेकता गतिशून्यं न वेदोऽयं प्रमाणं संवदत्युत। श्लोक 63 आदर्शमुखसामान्यं मुखस्येष्टं हि मानवैः मुखस्य प्रतिबिम्बो हि मुखाकारेण दृश्यते। श्लोक 64 यत्र यस्यावभासस्तु तयोरेवाविवेकतः जानातीति क्रियां सर्वो लोको वक्ति स्वभावतः। श्लोक 65 बुद्धेः कर्तृत्वमध्यस्य जानातीति ज्ञ उच्यते तथा चैतन्यमध्यस्य ज्ञत्वं बुद्धेः इहोच्यते। श्लोक 66 स्वरूपं चात्मनो ज्ञानं नित्यं ज्योतिः श्रुतेर्यतः न बुद्ध्या क्रियते तस्मान् नात्मनान्येन वा सदा। श्लोक 67 देहेऽहं प्रत्ययो यद्वज् जानातीति च लौकिकाः वदन्ति ज्ञानकर्तृत्वं तद्वद्बुद्धेः तथात्मनः। श्लोक 68 बौद्ध्यैस्तु प्रत्ययैरेवं क्रियमाणैश्च चिन्निभैः मोहिताः क्रिये ज्ञानम् इत्याहुस्तार्किका जनाः। श्लोक 69 तस्माद् ज्ञाभासमुद्धीनाम् अविवेकात् प्रवर्तिताः जानातीत्यादि शब्दश्च
प्रत्ययो या च तत्स्मृतिः। श्लोका 70 आदर्शानुविधायित्वं छायाया अस्य ते मुखे बुद्धिधर्मानुकारित्वं ज्ञाभासस्य तथेष्यते। श्लोका 71 बुद्धेस्तु प्रत्ययाः तस्माद् आत्मा भासेन दीपिताः ग्राहका इव भासन्ते दहन्तीवोल्मुखादयः। श्लोका 72 स्वयमेवावभास्यन्ते ग्राहकाः स्वयमेव च इत्येवं ग्राहकास्तित्वं प्रतिषेधन्ति सौगताः। श्लोका 73 यद्ध्येवं नान्यदृश्यास्ते किं तद्वारणमुच्यताम् भावाभावौ हि तेषां यौ नान्यग्राह्यौ सदा यदि। श्लोका 74 अन्वयी ग्राहकस्तेषाम् इत्येतद् अपि तत्समम् अचितित्वस्य तुल्यत्वाद् अन्यस्मिन् ग्राहके सति। श्लोका 75 अध्यक्षस्य समीपे तु सिद्धिः स्याद् इति चेन्मतम् नाध्यक्षेनुपकारित्वाद् अन्यत्रापि प्रसङ्गतः। श्लोका 76 अर्थी दुःखी च यः श्रोता सत्वध्यक्षोत हेतरः अध्यक्षस्य च दुःखित्वम् अर्थित्वं च न ते मतम्। श्लोका 77 कर्ताध्यक्षः सदस्मीति नैव सद्ग्रहमर्हति सदेवासीति मिथ्योक्तिः श्रुतेरपि न युज्यते। श्लोका 78 अविविच्योभयं व्यक्ति श्रुतिश्चेत् स्याद् ग्रहस्तथा अस्मदस्तु विविच्यैव त्वमेवेति वदेद्यदि। श्लोका 79 प्रत्ययान्वयि निष्ठत्वमुक्तो दोषः प्रसज्यते त्वम् इत्यध्यक्ष निष्ठश्चेद् अहमध्यक्षयोः कथम्। श्लोका 80 सम्बन्धो वाच्य एवात्र येन त्वमिति लक्षयेत् द्रष्टृदृश्यत्वसम्बन्धो यद्यध्यक्षे क्रिये कथम्। श्लोका 81 अक्रियत्वेऽपि तादात्म्यम् अध्यक्षस्य भवेद् यदि आत्माध्यक्षो ममास्तीति सम्बन्धाग्रहणेन धीः। श्लोका 82 सम्बन्धग्रहणं शास्त्राद् इति चेन् मन्यसे नहि पूर्वोक्ताः स्युः त्रिधा दोषा ग्रहो वा स्यान् ममेति च। श्लोका 83 अदृशिदृशिरूपेण भाति बुद्धिर्यदा सदा प्रत्यया अपि तस्याः स्युः तप्तायो विस्फुलिङ्गवत्। श्लोका 84 आभासस्तदभावश्च दृशेः सीम्नो न चान्यथा लोकस्य युक्तितः स्यातां तद्ग्रहश्च तथा सति। श्लोका 85 नन्वेवं दृशि संक्रान्तिः अयः पिण्डोऽग्निवद्भवेत् मुखाभासवदित्येतद् आदर्शे तन्निराकृतम्। श्लोका 86 कृष्णायो रोहिताभासम् इत्येतद् दृष्टमुच्यते दृष्टदार्ष्टान्तुल्यत्वं न तु सर्वात्मना क्वचित्। श्लोका 87 तथैव चेतनाभासं चित्तं चैतन्यवद्भवेत् मुखाभासो यथादर्श आभासश्चोदितो मृषा। श्लोका 88 चित्तं चेतनमित्येतद् शास्त्रयुक्तिविवर्जितम् देहस्यापि प्रसङ्गः स्यात् चक्षुरादेस्तथैव च। श्लोका 89
तदप्यस्त्विति चेत्तन् न लोकायतिकसङ्गतेः न च धीर्दृशिरस्मीति यद्याभासो न चेतसि। श्लोका 90 सदस्मीति धियो भावे व्यर्थं स्यात् तत्त्वमस्यपि युष्मदस्मद्विवेकज्ञे स्याद् अर्थवदिदं वचः। श्लोका 91 ममेदं प्रत्ययौ ज्ञेयौ युष्मद्येव न संशयः अहम् इत्यस्मदिष्टः स्याद् अयमस्मीति चोभयोः। श्लोका 92 अन्योन्यापेक्षया तेषां प्रधानगुणतेष्यते विशेषणविशेषत्वं तथा ग्राह्यं हि युक्तितः। श्लोका 93 ममेदं द्वयमप्येतन् मध्यमस्य विशेषणं धनी गोमान् यथा तद्वद् देहोऽहं कर्तुरेव च। श्लोका 94 बुद्ध्यारूढं सदा सर्वं साहं कर्ता च साक्षिणः तस्मात् सर्वावभासोऽज्ञः किञ्चिदप्यस्पृशन् सदा। श्लोका 95 प्रतिलोमम् इदं सर्वं यथोक्तं लोकबुद्धितः अविवेकधियामस्ति नास्ति सर्वं विवेकिनाम्। श्लोका 96 अन्वयव्यतिरेकौ हि पदार्थस्य पदस्य च स्यादेतद् अहम् इत्यत्र युक्तिरेवावधारणे। श्लोका 97 नाद्राक्षमहमिति अस्मिन् सुषुप्तेऽन्यन्मनागपि न वारयति दृष्टिं स्वां प्रत्ययं तु निषेधति। श्लोका 98 स्वयं ज्योतिर्न हि द्रष्टुः इत्येवं संविदो स्थिताम् कौटस्थ्यं च तथा तस्याः प्रत्ययस्य च लुप्तताम् स्वयमेवाब्रवीत् शास्त्रं प्रत्ययावगति पृथक्। श्लोका 99 एवं विज्ञातवाक्यार्थे श्रुतिलोकप्रसिद्धितः श्रुतिस्तत्त्वमसीत्याह श्रोतुर्मोहापनुत्तये। श्लोका 100 ब्रह्मा दाशरथेर्युद्वद् उक्तैवापानुदत्तमः तस्य विष्णुत्वसम्बोधे न यत्नान्तरमूचिवान्। श्लोका 101 अहं शब्दस्य या निष्ठा ज्योतिषी प्रत्यगात्मनि सैवोक्ता सदसीत्येवं फलं तत्र विमुक्तता। श्लोका 102 श्रुतमात्रे न चेत् स्यात् कार्यं तत्र भवेत् ध्रुवं व्यवहारात् पुरापीष्टः सद्भावः स्वयमात्मनः। श्लोका 103 अशनायादिनिर्मुक्त्यै तत्काला जायते प्रमा तत्त्वम् अस्यादिवाक्यार्थे त्रिषु कालेष्वसंशयः। श्लोका 104 प्रतिबन्धविहीनत्वात् स्वयं चानुभवात्मनः जायेतैव प्रमा तत्र स्वात्मन्येव न संशयः। श्लोका 105 किं सदेव अहमस्मीति किं चान्यत् प्रतिपद्यते सदेव चेदहं शब्दः सता मुख्यार्थ इष्यताम्। श्लोका 106 अन्यच्छेत् सदहङ्ग्राह प्रतिपत्तिर्मृषैव सा तस्मान् मुख्याग्रहे नास्ति वारणावगतेरिह। श्लोका 107 प्रत्ययी प्रत्ययश्चैव यदा भासौ तदर्थता तयोरचितिमत्वाच्च चैतन्ये कल्प्यते फलम्। श्लोका 108 कूटस्थेऽपि फलं योग्यं राजनीव जयादिकं तदनात्मत्वहेतुभ्यां
क्रियायाः प्रत्ययस्य च। श्लोक 109 आदर्शस्तु यदाभासो मुखाकारः स एव सः यथैवं प्रत्ययादर्शे यथाभासस्तदा ह्यहम्। श्लोक 110 इत्येवं प्रतिपत्तिः स्यात् सदस्मीति च नान्यथा तत्त्वम् इत्युपदेशोऽपि द्वाराभावादनर्थकः। श्लोक 111 श्रोतुः स्याद् उपदेशश्चेद् अर्थवत्त्वं तथा भवेत् अध्यक्षस्य न चेदिष्टं श्रोतृत्वं कस्य तद्भवेत्। श्लोक 112 अध्यक्षस्य समीपे स्याद् बुद्धेरेवेति चेन्मतम् न तत्कृतोपकारोऽस्ति काष्ठाद् यद्वन्न कल्प्यते। श्लोक 113 बुद्धौ चेत् तत्कृतः कश्चिन् नन्वेवं परिणामिताम् आभासेऽपि च को दोषः सति श्रुत्याद्यनुग्रहे। श्लोक 114 आभासे परिणामश्चेन्न रज्ज्वादिनिभत्ववत् सर्पादेश्च तथा वोचम् आदर्शे च मुखत्ववत्। श्लोक 115 नात्मा भासत्वसिद्धिश्चेद् आत्मनो ग्रहणात् पृथक् मुखादेस्तु पृथक् सिद्धिः इह त्वन्योन्यसंश्रयः। श्लोक 116 अध्यक्षस्य पृथक् सिद्धावाभासस्य तदीयताम् आभासस्य तदीयत्वे यद्यक्षव्यतिरिक्तताम्। श्लोक 117 नैवं स्वप्ने पृथक् सिद्धे प्रत्ययस्य दृशेस्तथा रथादेस्तत्र शून्यत्वात् प्रत्ययस्यात्मनाग्रहः। श्लोक 118 अवगत्या हि संव्याप्तः प्रत्ययो विषयाकृतिः जायते स यदाकारः स बाह्यो विषयो मतः। श्लोक 119 कर्मेप्सिततमत्वात् स तद्वान् कार्ये नियुज्यते आकारो यत्र चार्प्येत करणं तदिहोच्यते। श्लोक 120 यदा भासेन संव्याप्तः स ज्ञातेति निगध्यते त्रयमेतद् विविच्यात्र यो जानाति स आत्मवित्। आदिशङ्करास् उपदेशसाहस्री Chapter 18 Shloka 1 to Shloka 120. As the shloka is too long for a single video, I have divided the entire shlokas into 4 parts. This is the third part. Chapter 18 Shloka 1 येनात्मना विलीयन्त उद्भवन्ति च वृत्तयः नित्यावगतये तस्मै नमोऽधिप्रत्ययात्मने। श्लोक 2 प्रमथ्यवज्रोपमयुक्तिसम्भृतैः श्रुतेररात्रिं शतशो वचोऽसिभिः ररक्ष वेदार्थिनिधिं विशालधीर्नमो यतीन्द्रियाय गुरोर्गरीयसे। श्लोक 3 नित्यमुक्तः सदैवास्मीत्येवं चेन्न भवेन्मतिः किमर्थं श्रावयत्येवं मातृवच्छ्रुतिरादृता। श्लोक 4 सिद्धादेवाहमित्यस्माद् युष्मद्धर्मो निषिध्यते रज्ज्वाम् इवाहि धीर्युक्ता
तत्त्वमित्यादिशासनैः। श्लोका 5 शास्त्रप्रामाण्यतो ज्ञेयां धर्मादेरस्थिता यथा विशापोः यथा ध्यानाद् स्मृतिः स्यात् पाप्मनस्तथा। श्लोका 6 सद्ब्रह्माहं करोमीति प्रत्ययावात्मसाक्षिकौ तयोरज्ञानजस्यैव त्यागो युक्ततरो मतः। श्लोका 7 सदस्मीति प्रमाणोत्थ धीरन्यातन्निबोद्भव प्रत्यक्षादिनिभावापि बाध्यते दिग्भ्रमादिवत्। श्लोका 8 कर्ता भोक्तेति यच्छास्त्रं लोकबुद्ध्यनुवादितत् सदस्मीति श्रुतेर्जाता बाध्यते नित्यैतयैव धीः। श्लोका 9 सदेव त्वमसीत्युक्ते नात्मनो मुक्ततां स्थिरां प्रपद्यते प्रसञ्चक्षामतो युक्त्यानुचिन्तयेत्। श्लोका 10 सकृदुक्तं न गृह्णाति वाक्यार्थज्ञोऽपि यो भवेत् अपेक्षते त एवान्यद् अवोचामद्वयं हि तत्। श्लोका 11 नियोगो प्रतिपन्नत्वात् कर्मणां स यथा भवेत् अविरुद्धो भवेत् तावद् यावत् संवेद्यता दृढा। श्लोका 12 चेष्टितं च तथा मिथ्या स्वच्छन्दः प्रतिपद्यते प्रसङ्ख्यानमतः कार्यं यावदात्मानुभूयते। श्लोका 13 सदस्मीति च विज्ञानमक्षजो बाधते ध्रुवं शब्दोत्थं दृढसंस्कारो दोषैश्चाकृष्यते बहिः। श्लोका 14 श्रुतानुमानजन्मानौ सामान्यविषयौ यतः प्रत्ययवक्षजो वश्यं विशेषार्थो निवारयेत्। श्लोका 15 वाक्यार्थप्रत्ययी कश्चित् निर्धुक्को नोपलभ्यते यदि वा दृश्यते कश्चिद् वाक्यार्थश्रुतिमात्रतः। श्लोका 16 निर्धुक्कोऽतीतदेहेषु कृतभावोऽनुमीयते चर्या नो शास्त्रसंवेद्या स्याद् अनिष्टं तथा सति। श्लोका 17 सदसीति फलं चोक्त्वा विधेयं साधनं यतः न तदन्यत् प्रसङ्ख्यानात् प्रसिद्धार्थमिहेष्यते। श्लोका 18 तस्मादनुभवायैव प्रसंचक्षीत यत्नतः त्यजन् साधन तत्साध्य विरुद्धं शमनादिमान्। श्लोका 19 नैतदेवं रहस्यानां नेति नेत्यवसानतः क्रियासाध्यं पुराश्राव्यं न मोक्षो नित्यसिद्धतः। श्लोका 20 पुत्रदुःखं यथाध्यस्तं नित्या दुःखे स्व आत्मनि अहं कर्ता तथाध्यस्तं पित्रा दुःखे स्व आत्मनि। श्लोका 21 सोऽध्यासो नेति नेतीति प्राप्तवत् प्रतिषिध्यते भूयोऽध्यासविधिः कश्चित् कुताश्चिन्नोपपद्यते। श्लोका 22 आत्मनीह यथाध्यासः प्रतिषेधस्तथैव च मलाध्यासनिषेधौखे क्रियेते च यथा बुधैः। श्लोका 23 प्राप्तश्चेत् प्रतिषिध्येत मोक्षो नित्यो भवेद् ध्रुवम् अतो प्राप्तनिषेधोऽयं दिव्यज्ञचयनादिवत्। श्लोका 24 सम्भाव्यो गोचरे शब्दः
प्रत्ययो वा न चान्यथा न सम्भाव्यौ तदात्मत्वाद् अहं कर्तुस्तथैव च। श्लोका 25 अहं कर्तात्मनि न्यस्तं चैतन्ये कर्तृतादियत् नेति नेतीति तत्सर्वं साहंकर्ता निषिध्यते। श्लोका 26 उपलभिः स्वयं ज्योतिः दृशिः प्रत्यक्षदक्रियः साक्षात् सर्वानतरः साक्षी चेता नित्यो गुणोद्वयः। श्लोका 27 सन्निधौ सर्वदा तस्य स्यात् तदा भोऽभिमानकृत् आत्मात्मीयं द्वयं चातः स्यादहं मम गोचरः। श्लोका 28 जातिकर्मादिमत्वाद्धि तस्मिन् शब्दस्त्वहङ्कृति न कश्चिद् वर्तते शब्दः तदभावात् स्व आत्मनि। श्लोका 29 आभासो यत्र तत्रैव शब्दाः प्रत्यग्दृशिं स्थिताः लक्षयेयुर्न साक्षात् तमभिदद्युः कथञ्चन। श्लोका 30 न ह्यजात्यादिमान् कश्चिदर्थः शब्दैः निरूप्यते आत्माभासो यतोऽहङ्कृद् आत्मशब्दैः तथोच्यते। श्लोका 31 उल्मुखादौ यथाज्ञर्थाः परार्थत्वान् न चाञ्जसा मुखादन्यो मुखाभासो यथा दर्शानुकारतः। श्लोका 32 आभासान् मुखमप्येवम् आदर्शानुवर्तनात् अहं कृत्यात्मनिर्भासो मुखाभासवदिष्यते। श्लोका 33 मुखवत् स्थित आत्मान्यो अविविक्तौ तौ तथैव च संसारी च स इत्येक आभासो यस्त्वहङ्कृति। श्लोका 34 वस्तुच्छाया स्मृतेरन्यन् माधुर्यादि च कारणम् ज्ञैकदेशो विकारो वा तदाभासाश्रयः परे। श्लोका 35 अहङ्कर्तैव संसारी स्वतन्त्र इति केचन अहङ्कारादिसन्तानः संसारी नान्वयि पृथक्। श्लोका 36 इत्येवं सौगता आहुस्तत्र न्यायो विचार्यताम् संसारिणां कथात्वास्तां प्रकृतं त्वधुनोच्यते। श्लोका 37 मुखाभासो य आदर्शे धर्मो नान्यतरस्य सः द्वयोरेकस्य चेद् धर्मो विविक्तोऽन्यतरे भवेत्। श्लोका 38 मुखेन व्यपदेशात् स मुखस्यैवेति चेन्मतम् नादर्शानुविधानाच्च मुखे सत्यविभावतः। श्लोका 39 द्वयोरेवेति चेत्तन्न द्वयोरेवाप्यदर्शनात् अदृष्टस्य सतो दृष्टिः स्याद् राहोश्चन्द्रसूर्ययोः। श्लोका 40 राहोः प्रागेव वस्तुत्वं सिद्धं शास्त्रप्रमाणतः छायापक्षे त्ववस्तुत्वं तस्य स्यात् पूर्वयुक्तितः। श्लोका 41 छायाक्रान्तेर्निषेधोऽयं न तु वस्तुत्वसाधकः न ह्यर्थान्तरनिष्ठं सद् वाक्यमर्थान्तरं वदेत्। श्लोका 42 माधुर्यादि च यत्कार्यम् उष्णद्रव्याध्यसेवनात् छायाया न तदृश